गर्भधं तमजासि गर्भधं महा श्वेतांगं श्वेतवस्त्रं श्वेतकुसुमितगणे पूजितं श्वेतगन्धे क्षीराब्धो रत्नदीपे सुरतरुविमलं रत्नसिंहासनं दौपीपाशाकुशाब्जजानो भयवृद्धे चन्द्रमौले त्रिनेत्रं वन्दे शामिष गणपतिममलं श्रीसमेतं प्रसन्नं हरिः ओं भद्रं कर्णेभिः शृणुयाम देवा भद्रं पक्षेमासभिजित्राः श्रीरङ्गेषु सुवाघुषस्तनो वहि देवहितं जदायुः ततमिन्नु शरदौ अन्ते दिव्यायताहनसग्राजरसन्दनो नाम्नं पुत्रासो यदपितरो भवन्ति मानौ मध्यादेदिकदायुवन्दुनः हरिः ओं द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिः रौगदयः शान्तिः वनस्पतयः शान्तिः विश्वे देवा शान्तिः ब्रह्म शान्तिः सर्वगो शान्ति शान्तिदेव शान्ति श्यामा शान्तिदेवी जतो यतः शमे हसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः। हरिः ओं गोमाताभ्यो नमो नमः। ओं गावो मे कृतः सन्तु गावो मे सन्तु पुष्टतः गावो मे हृदये सन्तु गवा मध्ये वसाम्यहम्। ओं गौमाताभ्यो नमो नमः। तातृवित्रोतनगमनेभ्यो नमः। प्रार्थनां पूर्वकं नमस्कारं समर्पयामि। या श्री स्वयं सकृतीनां भवने त्वलक्ष्मी पापात्मनां कृतदयां हृदयेषु बुद्धे श्रद्धा सतां कुलजनं प्रभवस्य लज्जा त्वं नतास्म परिपालय देवी विश्वं। हजी गौ माता ने चार लोगन गोल खबर है तो किम मुकेश भाई ने बताओ किम वर्णयाम तवरो कमचेन्त में तत् किंचात वेद्यमसुर क्षयकाल भूरे किंचा हवे सुचरितानि तवद्भुतानि सर्वेषु देव्यसुरदेव्यगणाधिकेषु ॐ स्वस्ति न इन्द्रो वदसुपाः सुसिनः भोगा विश्ववेदाः।